गोविंद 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 हरि गोविंद गोविंद हरि गोविंद कविरभिष्टोतः पवित्रे अधितोषते पुनानो घ्नपस्रिधाः एष इन्द्राय वायवे स्वर्गिर्परिषिच्यते पवित्रे दक्षसाधनः भिर्वीयते दिवो मूर्धा वृषा सुतः सोमवनेषु विश्वविद एष कव्युराचिक्रदत्पवमानो हिरण्ययुः इन्दुः सत्राजितस्तृतः सूर्येणः सते पवमानो अधिद्यवे पवित्रे वत्सरो मदाः एष शुष्म्याशिष्यदन्तरिक्षे वृषा हरिः पुमान इन्दुरिन्द्रमा षड्जस्य सूक्तस्य आङ्गिरसः प्रियमेधः पवमानः सोमो गायत्री एष वाजेहिताद्रभिर्विश्वविन्मलसस्पतिः अव्यो वारं विधावति पवित्रे अक्षरत्सवो देवेभ्यः सुतः विश्वाधामान्याभिषन् एष देवः शोभायते धियो नाममत्यः वृत्रः दशभिर्जामिभिर्यतः अभिद्रोणालिधावति एष सूर्यामलोचयत्पवमानो विचर्षणिः विश्वाधामानि विश्वविद शुष्म्यदाभ्यः सोमः पुनानो अर्षति देवावीराशंसः प्रास्यधारा इति षड्जस्य सूक्तस्य आङ्गिरसो नृमेधः पवमानः सोमो गायत्री प्रास्यधारा अक्षरं कृष्णः सुतस्योजासा देवा अनुप्रभूषाणः सप्तिं मृजन्ति भेदसो गृह्णन्तः कारवो गिरा ज्योतिर्जज्ञानमुख्यम् सुषः सोमता
प्रभुवसो वर्धा समुद्रमुख्यम् विश्वावसो संजयन् पवस्रसो मधाराया इनुद्वेषांसि सध्याग रक्षासु नो अरारुषस्वना सामस्य कस्याचित् निदो यत्रामुच्महे येन्दोपार्थिवं रजिं दिव्यं पावस्वधाराया युवन्तं शुष्ममाभारा प्रधारा इति षड्दस्य सूक्तस्य आङ्गिरसो बिन्दुः पवमानः सोमो गायत्री प्रधारा अस्य सुष्मिनो मृधा पवित्रे अक्षरन् पुराणो वाचामिष्यति इन्दुर्हियानः सोदृभिर्मृज्यमानः कनिक्रदत् यत्ति भग्नुमिन्द्रियम् आदशुष्वन् दृशाख्यम् वीरवन्तम् पुरस्पृहम् पवस्वसो मधाराया प्रसोमो अधिधाराया पवमानो अशिष्यदत् अभिद्रोणान्यासदम् अप्सुत्वा मधोमत्तमं हरिं हिन्वन्त्यद्रेभिः इन्द्रविन्द्राय पीतये सुनाकामधोमत्तमं सोममिन्द्राय वज्रिणे चारुं शर्धाय वत्सरम् प्रसोमासैति षड्दस्य सूक्तस्य राहु गणो गोतमः पवमानः सोमो गायत्री प्रसोमासस्वाध्याः पवमानसो अक्रमुः रयिं गृह्ण्वन्ति चेतानम् दिवस्पृथिव्या अधिभवेन्द्रोद्युम्नवर्धनः भवावाजानां पतिः तुभ्यं वाता अभिप्रियस्तुभ्यामर्षन्ति सिन्धावः सोमवर्धन्ति ते महाः आप्यायस्व समेतु ते विश्वतः सोमवृष्ट्यम् भवावाजस्य सङ्गते तुभ्यं गावो धृतं पयो बभ्रो दुदुग्रे अक्षितम् वर्षिष्ठे अधिसानावि स्वायुधस्य ते सतो भुवानस्य पते वयम् इन्दो सखित्वमुष्मसि प्रसोमास इति षड्दस्य सूक्तस्य आत्रेयस्या
श्वः पवमानः सोमो गायत्री प्रसोमा सोमच्युतश्रवासेनो मघो नः सुता विदधे अक्रमुः आरेन्द्रितस्य योषाणो हरिं हिन्वन्यद्रिभिः इन्दुमिन्द्राय पीतये आरीं हंसो यथा गणं विश्वस्याविवशन्वते अत्यो न गोभिरज्यते उभे सोमावचाकाशन् मृगो न तक्तो अर्षसि सीदम् धृतस्य योनिमा अभिगावो अनोषतयोषा दारमिव प्रियम् अगन्नादि यथा हितम् अस्वेदे द्युमद्यशो मघवद्भ्यश्च मह्यम् च सनिं मेधामुतश्रवाः प्रसोमासैषर्वचस्य सोक्तस्य आद्यस्त्रितः पवमानः सोमो गायत्री प्रसोमा विपश्चितो पान्नयन् योर्मयाः वरानि महिषा इव अभिद्रोणानि बभ्रवः शुक्राऋतस्य धाराया वारं गोमन्तमक्षरन् सुता इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमा अर्षन्ति विष्णवे तिस्रो वाच उदीरते गावो निमन्ति धेनवाः हरिरेति कनिक्रदते अभिब्रह्मीरनोषतयः वीरऋतस्य मातराः मर्मृज्यन्ते इव शिशुम् राजः सामुद्रां सगुरोऽस्मभ्यं सोमविश्वताः आवावस्वसहस्रिणाः प्रसुवान इति सनृतस्य सोक्तस्य आद्यस्त्रितः पवमानः सोमो गायत्री प्रसोवानो धारयातमेन्दर्हिन्वानो अर्षति योजसा सुत इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमो अर्षति विष्णवे वृषाणं वृषाभिर्यतं सुन्वन्ति सोममध्रीभिः दुहन्ति शक्मानापयाः भुवत्रितस्य मध्यो भुवदिन्द्राय मत्सरः संरूपैरज्यते हरिः
तस्य विष्टपम् दुहते वृष्णीमातरः चारुप्रियतामम् हविः समे नमः कृता इमा गिरो अर्षन्ति सस्रुताः धेनोर्वाश्रो आविवशते आनपस्वेति षड्जस्य सूक्तस्य आङ्गिरसः प्रभो वसो पवमानः सोमो गायत्री आनः पवस्वधाराया पवमानरयिम् पृथुम् यया ज्योतिर्विदासीनः इन्द्रो समुद्रमीन्धय पवस्व विश्वमेजया रायो धत्ता न ओजसा त्वया वीरेण वीरभूभिष्याममृतन्यतः क्षराणो अभिवार्यम् प्रवाजमिन्दोरिष्यति सिषा सन्वाजसा ऋषिः व्रतावीदान आयुधा तङ्गीर्भिर्वाचमीखयम् पूर्णानम् वासयामसि सोमञ्जनस्य गोपातिम् विश्वो यस्य व्रतेदनो धाधारधर्माणस्पते पुराणस्य प्रभो वासो असर्जयति षड्जस्य सूक्तस्य आङ्गिरसः प्रभो वसो पवमानः सोमो गायत्री असर्जिरथ्यो यथा पवित्रे चम्बो सुरः काश्मन्मालीन्यक्रमीण सवह्निः सोमजागृभिः पवस्वदेववीरति अभिकोशम् मधुश्रुतम् स नो ज्योतिंषि पूर्व्यपवामानविरोचय करत्वे दक्षाय नो हिनो शुम्भमानरतायुभिर्मृज्यमानो गभस्त्यो पवते वारे अव्यये स विश्वादाशुषे वसु सोमो दिव्यानि पार्थिवा पवतामान्तरिक्षा आदिवस्पृष्टमश्वयुर्गव्ययुः सोमरोहसि वीरयुः श्रावसस्पते ससुत इति षड्जस्य सूक्तस्य आङ्गिरसो रहुगणः पवमानः सोमो गायत्री ससुतः प्रीतये वृषा सोमः पवित्रे अर्षति विघ्नं रक्षांसि देवयोः स पवित्रे विचक्षणो हरिरर्षति धर्णसिः अभियोनिं कनिक्रदत् स भागीरो
पवमानो विधावति रक्षोहावारमव्ययम् सत्रितस्याधिसाना विपवमानो अरोचयत् जामिभिः सूर्यं सह समित्रः वृषा सुतो वारिभो विददाभ्यः सोमो वाजाभिवासरत् स्वदेवः कविनेशितो ओभिद्रोणानि धावति इन्दुरिन्द्राय मह्मना एष उस्येति षड्रजस्य सूक्तस्य आङ्गिरसो रहुगणः पवमानः सोमो गायत्री एष उस्य वृषारथो यो वारेभिरर्षति गच्छन् वाजं सहस्रिणम् एतन्त्रितस्य योषाणो हरिं हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये एतन्त्यं हरितो दशामर्मृज्यन्ते अपस्युवाः याभिर्मदाय शुम्भाते तनेशस्य मानुषीष्वाश्येनोलभिक्षुषीदति गच्छन् दारो न योषितम् एषस्य मध्यो रसो वाचष्टे दिवः शिशो य इन्दुर्वारमावीशत् एषस्य पीतये सुतो हरिर्षति धर्णसिः क्रन्दन् योनिमभिप्रिया आसुरस्य सूक्तस्य आङ्गिरसो बृहन्मतिः पवमानः सोमो गायत्री आसुरबृहन्मते परिप्रियेण धाम्ना यत्र देवा इति ब्रवन् परिष्कृण्वन् निष्कृतञ्जनाय यातयन्निशाः वृष्टिम् दिवः परिस्रवा सुत एति पवित्र आत्विषिन्दधान ओजसा विचक्षाणो विरोचयन् अयम् स यो दिवस्परि रघुयामा पवित्र सिन्धोरोर्मा व्यक्षारते आविवासन् परावतो अथो अर्वावतः सुतः इन्द्राय सिच्यते मधो समीचीना आनोषत हरिं हिन्वन्यद्रिभिः योधावृतस्यासीदता पुनः इति षड्रजस्य सूक्तस्य आङ्गिरसो बृहन्मतिः पवमानः सोमो गायत्री
वेदभिविश्वावृथो विचर्षणिः शुम्भन्ति विप्रम् धीतिभिः आयोगी वरुणो रोहद्गमदिन्द्रम् वृषा सुतः ध्रुवे सदा सीदति नो रयिम् महामिन्दोऽस्मभ्यम् सोमविश्वताः आपावस्व सहस्रिणम् विश्वासोमपवमानद्युम्नानि दवाभारा द्विदासहस्रिणीरिषाः स नः पुनान आभाररयिम् स्तोत्रे सुवीर्यम् ऋतुर्वर्धया गिराः पुनान इन्द्रवाभारसोमद्विपर्हासं रयिम् वृषन्निन्दो न उक्ष्यम् प्रयेगावलिति षड्रजस्य सूक्तस्य काण्वो मेध्याद्रिः पवमानः सोमो गायत्री प्रयेगाभो न भूर्णयस्त्वेषा अयासो अक्रामोः नन्दः कृष्णामपत्वजम् सुविदस्यामनामहे त्रिसेतुम् दुराव्यम् सावां सोदस्योमव्रता शृण्वे वृष्टेरिव स्वनः पवमानस्य शुष्मिणाः चरन्ति विद्युतो दिवि आपावस्वमहीमिषम् गोमादिन्दो हिरण्यवत् अश्वाभद्वाजावत्सुतः सपावस्व विचर्षण आमहीरोदासी प्रणा उषा सूर्यो न रश्मिभिः परिणः शर्मयन्त्याधाराय सोमविश्वताः सरारसेवाभिष्टकम् जनयन्निति षड्रजस्य सूक्तस्य काण्वो मेध्यातिथिः पवमानः सोमो गायत्री जनयन् रोचनादिवो जनयन् नप्सु सूर्यम् वसानोगा अपोहरिः एष प्रत्नेन मन्माना देवो देवेभ्यस्परि धाराया पवते सुतः वागृधानायतोर्वाये पवन्ते वाजासातये सोमा सहस्रापाजसः उतः प्रत्नमित्वयः पवित्रे परिषिच्यते क्रन्दम् देवा आजीजनत् अभिविश्वानिवार्याभिदेवामृता वृधाः सोमः पुनानो अर्षति गोमन्नः सोमवीरवदश्वा
कल्याण निधये निधये